चित्रकेतुप्रभानाभां सम्भानं ज्योतिष्मागुस्तेजस्सुनाथविद्युस्तपतपन्नो रोचनो रोचमान शोभन कल्याणः वृषशैलाधिपदेव दैवतन्नः वृषभाधीश्वर एव दैवतन्नः फणिशैलाधिपदेव दैवतन्नः भगवान् वेङ्कटदेव दैवतन्नः श्री श्रीनिवासः परदैवतन्नः श्री श्रीनिवासः परबन्धनं नः श्री श्रीनिवासः कुलदैवतन्नः श्री श्रीनिवासः परमागतिर्नः वक्त्राभ्ये भाग्यलक्ष्मीः करतलकमले सर्वदा धनलक्ष्मीः धोर्दण्डे वीरलक्ष्मीः हृदय सरसिजे भूतकारुण्यलक्ष्मीः खड्गाग्रे शौर्यलक्ष्मीः निखिलगुणगणाडम्बरे कीर्तिलक्ष्मीः सर्वाङ्गे सौम्यलक्ष्मीः त्वयि विजितां सर्वसाम्राज्यलक्ष्मीः श्रीर्वच्चस्वमायुष्यमारोग्यमाविधा शोभामानन्दनियते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठते श्रीलक्ष्मी पद्मावती देवी समेतस्य श्री प्रसन्न वेंकटेश्वर स्वामी परिपूर्ण अनुग्रह प्रसाद सिद्धिरस्ति भवन्तो महान्तो अनुगृह्णन्तु पार्वती देवी समेतस्य श्री चंद्रमौळेश्वर स्वामी परिपूर्ण अनुग्रह प्रसाद सिद्धिरस्ति भवन्तो महान्तो अनुगृह्णन्तु श्री भू समेतस्य अष्टमुख गणवेरुण्ड लक्ष्मी नारसिंह स्वामी परिपूर्ण अनुग्रह प्रसाद सिद्धिरस्ति भवन्तो महान्तो अनुगृह्णन्तु अधिदेवता प्रच्युतदेवता सहित आदित्यादि नवग्रह देवता नागदेवता इष्टदेवता कुलदेवता अनुग्रह प्रसाद सिद्धिरस्ति भवन्तो महान्तो अनुगृह्णन्तु आचन्द्रार्कं वंशाभिवृद्धिरस्तु उत्तरोत्तराभिवृद्धिरस्तु अतिशीघ्रमेव पुनर्दर्शनयोग्यता सिद्धिरस्तु। స్వామి అది మా ప్రజాస్వామ్య చిరుమల గారు ఈ మా సుమనీర్ బుక్ మేము 2017లో 25 సంవత్సరాల రజతోత్సవంలో శ్రీనివాసం అని చెప్పేసి మేము 25 సంవత్సరాలు పడిన మాదలు కానివ్వండి ఏదన్నా కానివ్వండి కృషి ఆ కృషి అంతా చిత్ర రూపంలో చూపించాము ఇందులో ఫోటోలతో చాలా తక్కువ రైటింగ్ ఉంటుంది అవే మీకు కథ అంతా చెప్తాయి.